विश्वबन्धुत्वमुद्घोषयत् पावनं विश्वमेकं कुटुम्बं समालोकयत्। नमो नमः प्रियाः श्रोतारः। सर्वादौ दीपोत्सव श्रृङ्खलायाः विशेषतः भ्रातृद्वितीयपर्वणः अशेषाभिः शुभकामनाभिः सह अभिवादनम्। संस्कृतसप्ताहिकी कार्यक्रमस्य नूतनम् अङ्कम् आदाय समुपस्थिता अहं कार्यक्रमप्रस्तोत्री डॉक्टर साधना शर्मा। प्रियाः श्रोतारः, जीवने नैतिकशिक्षा महत्वपूर्णा भवति। विदुरनीतेः श्लोकं श्रावयति अस्माकं सहयोगिनी निधि तिवारी। दिवसेनैव तत् कुर्यात् येन रात्रौ सुखं वसेत्, यावज्जीवं च तत् कुर्यात् येन प्रीत्य सुखं वसेत्। अर्थात दिन भर ऐसा काम करो जिससे रात में चैन की नींद आ सके। कलयुग केवल नाम आधारा, सुमिर सुमिर नर उतरहि पारा। तर्हि इदानीं प्रसंगांशे रामस्य स्तुतिं गायति अस्माकं सहयोगिनी रिंकू जोशी। कञ्जातपत्रायतलोचनाय कर्णावतं सोज्ज्वलकुण्डलाय कारुण्यपात्राय सुवंशजाय नमोऽस्तु रामाय सलक्ष्मणाय। विद्युन्निभाम्भोधसुविग्रहाय विद्याधरैः संस्तुतसद्गुणाय वीरावताराय विदोधिहन्त्रे नमोऽस्तु रामाय सलक्ष्मणाय। संसक्तदिव्यायुधकार्मुकाय समुद्रगर्वापहरायुधाय सुग्रीवमित्राय सुरारिहन्ते नमोऽस्तु रामाय सलक्ष्मणाय। श्रीरामस्य रमणीया स्तुतिः। जागरूकाः श्रोतारः, विश्वस्य वृत्तान्तं श्रावयति अस्माकं सहयोगिनी कामना झाः। प्रधानमन्त्री नरेन्द्र मोदी स्पेन् देशस्य च प्रधानमन्त्री पेड्रो साञ्चेज इत्येषः गुजरातस्य वडोदरायां C-95-200 इत्याख्यस्य विमानस्य विनिर्माण सौविध्यस्य उद्घाटनं कृतवन्तौ। प्रधानमन्त्री श्रीमोदी गुजरातस्य अमरेली स्थाने भूयो अपि 5,000 कोटिरूप्यकाणां परियोजनानाम् आधारशिलाम् अपि स्थापितवान्। केन्द्रीय गृहमन्त्री अमित शाह नवदिल्ल्यां मेजर ध्यानचन्द क्रीडाङ्गणे रन फॉर यूनिटी इत्येतां धावनक्रीडां हरितध्वजं प्रदर्शितवान्। सम्पूर्णे देशे दीपावलीपर्वणः उत्साहस्य च तरङ्गेन आमान्यते। उत्तरप्रदेशे अयोध्यायां दीपावल्याः पूर्वसन्ध्यायां भव्यः दीपोत्सवाः आयोजिताः। साप्ताहिकी वार्ता श्रुता अस्माभिः। भो ज्ञान विज्ञान पिपासवः अस्माकं श्रोतारः, ज्ञान विज्ञान अंशे संवादाय समुपस्थितोऽस्ति वचो युक्ति विशेषज्ञः डॉक्टर उमा महेश्वर एन विद्वान् अष्टावधानी। संवादं साधयति सहयोगिनी निधि झाः। शृणुमस्तावत्। प्रियाः बान्धवाः, साक्षात्कार प्रसारणाय साधित संपर्काः विशिष्टाः जनाः सन्ति सुरभारती क्रान्तिकारिणः डॉक्टर उमा माहेश्वर महाभागाः। एते आभारतं प्रवसन्तः अनेकविधेषु संस्कृत सारस्वत कार्येषु आत्मनं व्यापारयन्ति। भवताम् आकाशवाणी पक्षतः प्रणति पुरस्सरम् अहं निधि झाः स्वागतं कुर्वे। आर्य संस्कृत जगति वाचो युक्तयः तथा नाद्रियन्ते यथा अन्यासु भाषासु आद्रियन्ते। आर्य भवद्भ्यः वाचो युक्तिः इति विषये शोधकार्यमपि आचरितम्।
तर्हि कृपया अस्मान् श्रोतृगणान् वाचोयुक्तिः विषये अवबोधयन्तु। यत् का नाम वाचोयुक्तिः? नमो नमः निधिवर्ये। आकाशवाण्याः देहलीकेन्द्रे वाचोयुक्तीनां चिन्तनानि प्रसारयितुम् अवकाशः कल्पितः इति अत्यन्तं धन्योऽस्मि। एवं वाचोयुक्तिः नाम का इति जिज्ञासा सर्वत्राप्यस्ति। किञ्चिदिव इदानीं परिचितपूर्वः अयं शब्दः। वाचोयुक्तिः इत्यत्र आदौ शब्दमर्यादया परिचिन्त्यमाने वाग्दिक्पश्यद्भ्यो युक्तिदण्डहरेषु इत्यनेन वार्तिकेन वाचोयुक्तिः दिशोदण्डः पश्यतो हरः इति त्रीणि पदानि निष्पद्यन्ते। तत्र वाचोयुक्तिः इति शब्दस्य अर्थमर्यादया कः शब्दः इति प्रश्ने कृते सति अयं शब्दः बहुधा प्राचीनवाङ्मये प्रयुक्तः एव। अमरकोशे वाचोयुक्तिपटुर्वाग्मी वावदूकोतिवक्तरी इत्यत्र वाचोयुक्तिपटुः इति प्रयोगः दृश्यते। एवमेव लटकमेलकप्रहसने विषमैव भवतां डुण्डोळिग्रामवासिनां वाचोयुक्तिः इत्यत्र तत्रापि प्रयोगः दृश्यते। एवं भाष्येऽपि बहुधा एषैषा वाचोयुक्तिः इति प्रयोगः दृश्यते। एवं भूवादयो धातवः इत्यस्मिन् सूत्रे भाववचनो धातुः क्रियावचनो धातुः इति पक्षद्वयम् उपात्तं। तत्रापि वाचोयुक्तिः इति शब्दः अस्माभिः विलोक्यते कातर्हीयं वाचोयुक्तिः इत्यनेन प्रयोगेण। एवं वाचोयुक्तिः इति शब्दः बहुधा प्राचीनानां परिचितः एव, परन्तु सङ्कल्ल्य इदं सर्वं परिशील्य अस्माभिः निरूप्यते चेत् एवं कश्चन अर्थः अस्माभिः सम्प्राप्यते। विलक्षणार्थगर्भितपदम् अथवा तादृशार्थगर्भितवाक्यं वाक्यगुच्छं वा वाक्यं वाचोयुक्तिः इति अस्माभिः वक्तुं शक्यते। तत्र अथवा बहुभिः वाक्यैः निर्वहणीयः प्रसङ्गः सन्दर्भो वा केनचिदेकेन पदेन अथवा लघुवाक्येन निरूपितं चेत् तत्रापि वाचोयुक्तिशब्देन निर्वहणं शक्यम् अथवा निरूपयितुं शक्यम्। एवं अर्थविशेषे कस्यचन शब्दस्य निवेशोऽपि वाचोयुक्तिशब्देन निरूपयितुं शक्यं। तथा वाचोयुक्तिः विज्ञातुं शक्यते। कानिचित् उदाहरणानि दृष्टानि चेत् रामबाणः, भगीरथप्रयत्नः, सुग्रीवाज्ञा, त्रिशङ्कुस्थितिः, भीष्मप्रतिज्ञा, उत्तरपौरुषम् एवं बहुधा वाचोयुक्तयः विलसन्ति वाङ्मये। एवं कूपमण्डूकः, क्षतेक्षारम् इत्यादीनि वाचोयुक्तिपदानि अस्माभिः विलोक्यन्ते। तत्र किञ्चिदेव परिशीलितं चेत् यः लोकज्ञानशून्यः, इतरसम्पर्करहितः, केवलमेकस्मिन्नेव स्थाने भवति, जगत्यः न जानाति, तादृशः उच्यते कूपमण्डूकः इति। एवं क्षतेक्षारमित्यस्यापि तादृशमेव। इदानीमेव किञ्चित् कष्टमस्ति जीवने, पुनः कष्टान्तरं तत्र आपन्नं चेत् तेन अत्यन्तं दग्धाः भवन्ति जनाः। एवं क्षते व्रणे पुनः क्षारसेकेन तत् क्षतं पुनः पुनः व्रणित नाम अत्यन्तं ज्वलति, नाम कष्टे कष्टान्तरस्य आपत्तिः। एतस्य उच्यते क्षते क्षारमिति। एवं वाचोयुक्तयः अत्यन्तं विलक्षणाः प्रयोगस्वारस्यं वर्धयन्ति इति अस्माभिः ज्ञातुं शक्यते। बहु समीचीनम् आर्य। सम्प्रति मनसि जिज्ञासा वरिवर्ति यत् वाचोयुक्तयः आधिक्येन कुत्र उपलभ्यन्ते, किञ्च कुतः अपेक्षिताः? एवम् अत्युत्तमः प्रश्नः। तत्र वाचोयुक्तयः कुत्र उपलभ्यन्ते किञ्च किमर्थम् अपेक्षिताः इति। तत्र वाचोयुक्तयः कुत्र उपलभ्यन्ते इत्यस्य वस्तुतः वाचोयुक्तीनां निधिः नाम रामायणम्, अस्माकं संस्कृतवाङ्मयञ्च। वाङ्मये नानाग्रन्थेषु, नानास्थानेषु, नानादर्शनेषु आवाङ्मयं वाचोयुक्तयः प्रयुक्ताः विलोक्यन्ते। इदानीं रामायणे आदावेव पाणावामलकम् इति प्रयोगः, करतलामलकम् इति प्रयोगाः अस्माभिः दृश्यन्ते। पाणावामलकम् इति तत्र प्रयोगः नाम समग्ररामकथा रामायणरचनायाः प्राक् वाल्मीकिना करतलामलकी कृता आसीत्, नाम तथा अधिकारः सम्प्राप्तः आसीत् इति उच्यते। एवं रामायणे दक्षिणो बाहुः इत्यपि वाचोयुक्तिः लक्ष्मणस्य वर्णनकाले दृश्यते। कर्पूरचरितभाणः इति कश्चन ग्रन्थः, तद्ग्रन्थे चषकचुम्बनमात्रपरः इति प्रयोगः दृश्यते। तन्नाम यस्तावत् बहिरेव रमते अन्तः सत्त्वं न गृह्णाति सः उच्यते चषकचुम्बः इति। एवं रुक्मिणीहरण इह मृगे को मे द्वितीयां जिह्वां दास्यति इति राज्ञः पुरस्तात् एवं निवेदिते सति मम वचनं कः समर्थयते इति अभिप्राये सः प्रयोगः। एवं दूतवाक्ये चर्वितचर्वणम् इत्यर्थे पिष्टपेषणम् इति प्रयोगः दृश्यते। त्रिपुरदाह डिमे
भस्मनिहुतं नाम सर्वं निष्प्रयोजकत्वेन जातम् इति भस्मनिहुतम् इति प्रयोगः दृश्यते। मृच्छकटिके श्वेदकाकीयः इति प्रयोगः विलोक्यते। तत्र यः विद्यमानम् अन्यथा गोपायति सः उच्यते श्वेतकाकीयः इति। एवं रामायणे एव सुन्दरकाण्डे मया रामकार्यार्थं प्लवमानस्य हनुमतः साह्यं नाचरितं चेत् जनाः किं चिन्तयेयुः, अहं तेषां दृष्ट्या सर्ववाच्यः भवेयम् इति। सर्ववाच्यः इति शब्दः अत्र वाचोयुक्तिरूपेण विलक्षणार्थगर्भितः। एवं वाचोयुक्तयः बहुत्र लभ्यन्ते, केवलम् इह दिङ्मात्रमिह दर्शितं। तत्र किमर्थम् अपेक्षिताः इति प्रश्नः कृतः। वस्तुतः संस्कृतसम्भाषणक्षेत्रं महता मानेन वर्धमानमस्ति। शोधक्षेत्रं, साहित्यक्षेत्रम्, एवं संस्कृतपत्रिकाक्षेत्रं स्यात्, यूट्यूब् इत्यादिषु चित्रनिर्माणक्षेत्रं स्यात्, सर्वात्मना वर्धमानमस्ति। अतः तत्र सर्वत्रापि स्वारस्येन प्रयोगाः करणीयाः चेत् वाचोयुक्तयः अनिवार्याः। अतः वाचोयुक्तयः अपेक्षिताः। साधु आर्य, प्रभागस्यास्य अन्तिमे चरणे स्वरसाः काश्चन वाचोयुक्तिः इतोपि श्रावयन्तु। एवं स्वरसाः वाचोयुक्तयः परसहस्रमानेन विद्यन्ते संस्कृतवाङ्मये। मातृभाषास्वपि वाचोयुक्तयः अत्यन्तं विलसन्ति। स्वरसाः बह्व्यः सन्ति, काश्चन इह उदाह्रियन्ते। तत्र रावणेन अङ्गुल्या न समो रामः इति कश्चन प्रयोगः क्रियते, सुन्दरी वाचोयुक्तिः। ये अत्यन्तं मन्दतया जीवन्ति, ये त्वरया कार्याणि न सम्पादयन्ति, ते शीतकशब्देन प्रयुज्यन्ते। ये अत्यन्तं त्वरया कार्याणि साधयन्ति, अत्यन्तम् उत्साहिनो भवन्ति, ते उष्णकशब्देन प्रयुज्यन्ते। एवमेव काकपेया नदी इत्यपि शब्दः अस्ति। तलस्पर्शी, पल्लवग्राही, क्षतेक्षारं, गोष्पदे हतः, गोष्पदायते, त्रिडादयन्ते, नायं मे पादरजसापि तुल्यः इति कालिदासस्य वाचोयुक्तिः। जङ्गाबलमिति वाचोयुक्तिः। मशकनाशं नष्टः, कदलीलावमलावीति इति स्यात्, गजभञ्जं बभञ्ज इति स्यात्, पिष्टपेशं पेशितः इति वाचोयुक्तिः। शयोत्थायं धावति इति वाचोयुक्तिः। वनमेकपदे गतः इति वाचोयुक्तिः। एवं बह्व्यः वाचोयुक्तयः आवाङ्मयं विभूषिताः विलोक्यन्ते। तत्र शयोत्थायं धावति इति अत्यन्तं त्वरया प्रवर्तते इत्यर्थे णमुल् प्रत्यये विद्यमाना वाचोयुक्तिः। गोष्पदे हतः इति कश्चन प्रयोगः अस्ति। समग्रं सागरं सः लङ्घितवान्, अन्ते गोष्पदे हतः खलु इति सीता प्रयुङ्क्ते। नाम मायाशिरः रामलक्ष्मणयोः दर्श्यते। तत्काले एवं प्रयोगः सीतया क्रियते, अन्तिमक्षणे सः गतः खलु इति। नाम मायाशिरसि अभ्युपगत्य सः प्रयुङ्क्ते, परन्तु तथा अन्ततो गत्वा न भवति। एवं वनमेकपदे गतः इति प्रयोगस्तु अत्यन्तं रुचिरः। नाम अविचार्य अवितर्कैव गतः खलु इति रावणेन प्रयुज्यमाना सा वाचोयुक्तिः। एवं अभिक्तिचित्रायितः इति कौमुद्यां कश्चन प्रयोगः अस्ति। नाम आधारं विना पूर्वपक्षं यः उपस्थापयति तदर्थे सः प्रयोगः अस्ति। एवम् अत्यन्तं विलक्षणाः बह्व्यः वाचोयुक्तयः शास्त्रे, दर्शने, वाङ्मये, काव्ये उपलभ्यन्ते। विशेषतः रूपकसाहित्ये लभ्यन्ते। एवम् अत्र कश्चन वाचोयुक्तिचिन्तनप्रवर्तनाय अवकाशः कल्पितः, तेन अत्यन्तं धन्योऽस्मि। नमो नमः। आचार्येभ्यः धन्यतावचनमाविष्क्रियते सप्रश्रयम्। भवतां वचांसि किमप्यभिनवं संस्कृतजगति साधयितुं सत्प्रेरयति सफलेतयेमिति। धन्यवादाः। नूनं संस्कृतस्य विविधज्ञानेन आप्लुताः वयम्। इदानीं संस्कृतजगतः समस्ताः वार्ताः श्रावयति अस्माकं सहयोगिनी डॉक्टर सुषमा कुमारी। दर्भङ्गा शास्त्रार्थ सभैका अद्भुतस्य संगमे विद्यार्थिनः स्वविद्वत्तायाः अनुपमं संगमं प्रदर्शितवन्तः। अत्र स्नातकोत्तर सभागारे बुधवासरे आयोजिता शास्त्र संवर्धिनी परिषत् शास्त्रार्थ सभा संस्कृतस्य गौरवमय परम्परां नवमिते आयामे प्रतिष्ठितवती। संयुक्त राष्ट्र स्थापना दिवसावसरे कामेश्वर सिंह दर्भङ्गा संस्कृत विश्वविद्यालयस्य पीजी इति स्नातकोत्तर साहित्य विभागस्य प्राध्यापकः डॉक्टर संतोष कुमार पासवानः जम्बूद्वीप पद्मश्री सम्मानेन सम्मानितवान्। नवदिल्ल्यां श्री लाल बहादुर संस्कृत विश्वविद्यालये पञ्जीकरणं विहितम्। अत्र बैंकेषु खादोद्घाटन प्रक्रिया प्रारब्धा जाता। समस्त पदाधिकारिणः स्वीय प्रपत्राणि पूरयित्वा स्व प्रमाणितमपि कृत्वा अत्र उपलब्धं कारयेयुः।
नवदिल्लीस्थ श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालये मालवीय मिशन अध्यापक प्रशिक्षण केन्द्रे मासीय आवासीय अनिवार्य प्रशिक्षण नवंबर 5 तारिकातः प्रारब्धः। कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालये दरभंगायां बहुषु NSS एकांशेषु दरभंगा जनपद अंतर्गतेषु भारत सर्वकार युवा कार्यक्रमांतर्गतेषु खेल मंत्रालय निर्देशानुसारं ये दिवाली माई भारत वाली इति विषयान्तर्गतम् आपणेषु स्वच्छता यातायात नियन्त्रणाधारित विभिन्न स्थलेषु विभिन्न कार्यक्रमाः समायोजिताः। एतादृशी वार्ता प्रसरेत् विश्वस्मिन् इति कामये। इदानीम् अंशः बालानां कृते। तर्हि ईसप् कथां श्रावयति अस्माकं सहयोगी सुरेश चन्द्र शर्मा। बालाः, अद्य अहम् एकां रोचपूर्णां शिक्षाप्रदां च कथामेकां श्रावयामि। बकस्य शृगालस्य च मित्रता आसीत्। एकदा शृगालः बकं भोजनार्थं स्वगृहम् आह्वयति। शृगालः स्थालिकायां पायसं परिवेशयति। बकस्य चक्षुः दीर्घः आसीत्। स्थालिकायां परिवेशितं पायसं बकः खादितुं न शक्नोति। शृगालः तस्य उपहासं करोति। पुनः कदाचित् बकः शृगालं भोजनार्थं स्वगृहम् आह्वयति। तदा सः गलन्तिकायां पायसं परिवेशयति। गलन्तिकायां परिवेशितं पायसं शृगालः खादितुं न शक्नोति। बकः तस्य उपहासं करोति। शृगालः अवगच्छति मम पूर्वकृतस्य एतत् फलम् इति। सः मित्रस्य क्षमां प्रार्थयते। तयोः मैत्री दृढा भवति। बालाः, अस्याः कथायाः सारः वर्तते शठं प्रति शाठ्यम्। नमो नमः। श्रुता बालकथा। श्रोतारः दृष्टं खलु, देश अलग वेश अलग, अलग न अंतर प्राण। इत्थम् अस्ति अस्माकं भारतम्। तर्हि एक भारत श्रेष्ठ भारत इत्यस्मिन् अंशे संस्कृत हिंदी कन्नड भाषां भाषते अस्माकं सहयोगिनी मुदिता वेतालः। प्रथमं वाक्यमस्ति सद्यैव किं पर्व आमानितम्। पहला वाक्य है अभी कौन सा पर्व मनाया गया है। कन्नड़ में इग याव हब्बवन्नु आचिरसलागुतदे। द्वितीयं वाक्यमस्ति सद्यैव दीपावली पर्व आमानितम्। दूसरा वाक्य है अभी दीपावली पर्व मनाया गया है। कन्नड़ में ईगस्ते दीपावली हब्बवन्नु आचरिसलागिदे। तृतीयं वाक्यमस्ति दीपावल्यां जनाः किं कुर्वन्ति। तीसरा वाक्य है दीपावली पर लोग क्या करते हैं। कन्नड़ में दीपावलीय दिवस जनरू एन मार्तारे। चतुर्थं वाक्यमस्ति दीपावल्यां जनाः महालक्ष्म्याः पूजनं कुर्वन्ति। चौथा वाक्य है दीपावली पर लोग महालक्ष्मी की पूजा करते हैं। कन्नड़ में दीपावलीय दिन जनरू महालक्ष्मी पूजे मार्तारे। पंचमं वाक्यमस्ति अस्मिन् दिने जनाः परस्परं सुखपूर्वकं मिलन्ति। पांचवा वाक्य है इस दिन लोग एक दूसरे से सुखपूर्वक मिलते हैं। कन्नड़ में आ दिन जनरू परस्पर भेटी आगतरे। धन्यवादाः। एक भारत श्रेष्ठ भारत अंशेन सह पुनरपि दीपोत्सवस्य शुभकामनाः कथयामि। प्रियाः श्रोतारः, समागता अस्ति अवसानवेला। अयि सुहृद्वर्याः, प्रियाः श्रोतारः, भवन्तः कार्यक्रमस्य सम्बद्धान् अनुभवान् अस्मभ्यं ईमेल माध्यमेन प्रेषयितुम् अर्हन्ति। अस्माकं ईमेल संकेतः वर्तते nsdsanskrit@gmail.com nsdsanskrit@gmail.com। आगामिनि सप्ताहे अस्मिन् एव समये नूतनम् अङ्कम् आदाय पुनः उपस्थापयिष्यामः। अहं डॉक्टर साधना शर्मा सर्वेभ्यः सादरम् अभिवादये। शुभं मंगलम्।